अध्यक्षवर्याः प्रोफेसर नीलाभ महोदयः, नीलाभ तिवारी महोदयः, बहुकालात् चिरपरिचिताः आत्मीयाः एवं च सह अध्यापकाः अपि अहं तैः सह अपि मिलित्वा कार्यं कृतवान्, तादृशाः महान्तः। एवं च अस्माकं मित्रमणयः मां प्रायः 4 वर्षेभ्यः राजकुमार महोदयेन सह मम परिचयः वर्तते। कश्चन उत्तमः कार्यक्रमः यत् समाजे सर्वेषां पक्षतः अपि कश्चन उत्तमः विचारः समाजे प्रेषणीयः इति। यः स्वीय स्वीय धर्मानुसारं स्वीय स्वीय समयानुसारं समाजे सर्वेषामपि एतत् दायित्वं भवति, स्वीयपक्षतः समाजे कीदृशं परिवर्तनम् आनेतव्यम्। सन्दर्भे अस्मिन् भवद्भिः यः कार्यक्रमः क्रियते आचर्यते स च महान् लाभकारकः भवति सर्वेषामपि। अद्य भवताम् आदेशानुसारं मया स्वीकृतः विषयः अथवा भवद्भिः दत्तः विषयः अस्ति भारतीय ज्ञानपरम्परायां मूल्यविचारः इति। यदि वयं 20 शिक्षानीतिं यदि वयम् अवलोकयामः तर्हि तत्र 20 शिक्षानीत्यां प्रधान उद्देशः भवति समग्रतायाः विकासः इति। पूर्वं तावत् ऑलराउंड डेवलपमेंट सर्वांगीण विकासः इति अस्माभिः उच्यते। सर्वांगीण विकासः प्रत्येकं व्यक्तेः सर्वांगीण विकासः इति। सर्वतो मूर्तित्व अर्थात् व्यक्तित्व विकासः इति। परम् अधुना नीतौ एषः उद्देशः स्वीकृतः यत् समग्र विकासः नाम व्यक्ति विकासद्वारा संपूर्ण समाजस्य भारतस्य राष्ट्र विकासः साधनीयः इति शिक्षानीतौ प्रथमे एव तत्र उद्देशः लिख्यते। तर्हि अन्यदपि लिखित्र NCF 2023 मध्ये यदि वयं 600 पेजेस् शिक्षा NCF करिकुलम फ्रेमवर्क पश्यामः चेत् राष्ट्रीय पाठ्यचर्या 2023 तत्र सर्वत्र उक्तमस्ति बहुत्र भारतीयस्य मूलं किं, भारतीय मूलम् अस्माकं पाठ्यचर्यायां स्वीकरणीयम्। यदि वयं भारतीयत्वम् अथवा भारतस्य मूलं यदि वयं स्वीकुर्मः, भारतस्य मूलं किं? वेदः खलु। वेद एव मूलं। कारणम् अस्माकं परंपरा वेद परंपरा, अस्माकं संस्कृतिः वेद संस्कृतिः, अस्माकं आचारः वेद संबद्ध आचारः, वेदे यदुक्तमस्ति तस्य तदेव आचारः। प्रथमं भारतीय ज्ञान परंपरायां मूल्य विचारः इति विषय प्रवेशे वयं प्रथमं मूल्यं नाम किमिति किञ्चित् विचार्य अनन्तरं भारतीय ज्ञान परंपरायां मूल्य विचारः कः इति चिन्तयामः। मूल्यं किम्? उदाहरणार्थम् एक वस्तु अस्ति, अस्य मूल्यं किम् इत्युक्ते अस्य महत्वानुसारम् अस्य रेट् निर्धारणं क्रियते। इतस्य महत्वं किं तदनुसारम् एकं रेट्। लेखनी अस्ति, लेखन्याः मूल्यं किम् इत्युक्ते वैल्यू किं? वैल्यू नाम रेट् इति। किमर्थम् एतस्य वस्तुनः मूल्यं 10 रूप्यकाणि इत्युक्तौ एतस्यां महत्वम् एतावदेव अस्ति, अतः एतस्य मूल्यं 10 रूप्यकाणि इति लौकिकभाषा। तदेव वयं संस्कृतवाङ्मये अथवा भारतीय संस्कृतौ कस्यचित् वस्तुनः वा नो चेत् कस्यचित् व्यक्तेः वा मूल्यं कथं निर्धार्यते इत्युक्ते तस्य महत्वानुसारं नाम गुणानुसारं शीलानुसारं
तस्य महत्त्वस्य निर्धारणं क्रियते। तर्हि वस्तुनः वा व्यक्तेः वा मूल्यनिर्धारणे समये तस्मिन् विद्यमानगुणाः महत्त्वानि आधार्य तस्य रेट् अथवा मूल्यं निर्धार्यते। तर्हि एतादृश टेक्निकल् नाम पारिभाषिकपदानि पूर्वं भारतीयज्ञानपरम्परायाम् एवं न उक्तं चेदपि मूल्यशब्दस्थाने गुणः अथवा महत्त्वम् इति प्रयुक्तम् अथवा आचारः इत्यपि प्रयुक्तमस्ति। मूल्यमिति पदम् अस्माभिः न प्रयुक्तं स्यात्, परन्तु किं प्रयुक्तम् इत्युक्ते मूल्यानि एतद् मूल्यविचारः अथवा एतद् मूल्यशास्त्रमिति न उक्तम्, आचारशास्त्रम्, आचारमीमांसा, मूल्यमीमांसा एव आचारमीमांसा इति नाम्ना उक्तमस्ति। तर्हि एतादृश आचारः सर्वत्र वेदतः आरभ्य काव्यपर्यन्तम् आचारमीमांसा एव प्रोक्ता अस्ति। यदि वयं वेदं स्वीकुर्मः चेत् भारतीयज्ञानपरम्परा का प्रायः ये पूर्वजाः एतस्मात् पूर्वं ये व्याख्यानं कृतवन्तः ते प्रायः भारतीयज्ञानपरम्परा का इति डेफिनेशन् अथवा परिभाषा कृता स्यात्, परिभाषा दत्ता स्यात्। परन्तु अहमपि मम दृष्ट्या अहमपि भारतीयज्ञानपरम्परा का इति किञ्चित् अहमपि विचारयामि यत् भारतीयज्ञानपरम्परा अनन्ता। अत एव केचन भारतीयज्ञानपरम्परा वदन्ति, केचन भारतीयज्ञानवाहिनी वदन्ति, केचन भारतीय ज्ञान अन्यनाम्ना वदेयुः कदाचित्, ज्ञान भारतीयज्ञानपरम्परा भारतीयज्ञानवाहिनी इति। वाहिनी नाम किं? वाहिनी निरन्तरप्रवाहिनी इत्यर्थः। ज्ञानस्य अन्तं किमपि नास्ति। प्रातः कस्मैचित् गुरुभिः सह चर्चायामासं। वेदः कति इत्युक्ते वेदः अनन्ताः इति वदन्ति। किमर्थं? वेदः वयं वदामः टेक्निकल्ली साङ्केतिकरूपेण वयं वदामः वेदः चत्वारः इति, त्रयाणां सम्भूतम् एकम् अथर्वण वेदः, चत्वारः वेदाः इति। परन्तु वेदपदस्य अर्थः वित् ज्ञाने इति खलु। तर्हि ज्ञानं कियत्? अनन्तं ज्ञानं। तर्हि अनन्तज्ञानम् इत्युक्ते अनन्ताः वेदाः इत्यर्थः। तर्हि अस्माकं परम्परायाम् अनन्तज्ञानः तस्य प्रत्येकं ज्ञानेन सह यदि वयं विचारयामः चेत् ज्ञान उपस्थापनेन सह, विज्ञानस्य उपस्थापनेन सह मूल्यं योजितमस्ति। नाम आचारः अपि योजितः अस्ति। केवलं ज्ञानेन तत्र न त्यक्तः वर्तते, ज्ञानेन सह आचारोऽपि योजितः। यदि वयं पश्यामः चेत् उदाहरणार्थ आयुर्वेदः इति अस्ति। आयुर्वेदः वस्तुतः विज्ञानमस्ति, परन्तु आयुर्वेदशास्त्रेण सह विज्ञानेन सह तत्र वैद्येन कथं भाव्यं, वैद्य अध्यापकेन कथं भाव्यं, वैद्यछात्रेण कथं भाव्यम् इति आचाराः उक्ताः सन्ति। तथैव आपस्तम्बादिधर्मसूत्राणि वा अथवा मनुस्मृतिर् वा यदि वयं पश्यामः चेत् गुरुणा कथं भाव्यं, शिष्येन कथं भाव्यम् इत्यपि उक्तमस्ति। यदि उपनिषदि पश्यामः चेत् उपनिषद् उच्यते यदि कश्चन शिष्यः स्नातकः भूत्वा यदा समाजं प्रति गच्छति, मातृदेवो भव, पितृदेवो भव, आचार्यदेवो भव, यानि अनवद्यानि कर्माणि ते तानि सेवितव्यानि नो इतराणि इति यानि करणीयानि समाजे गत्वा तानि कानि इति उपदिश्य समाजं प्रति प्रेषयन्ति। तत् केवलं डिग्री दानं न, डिग्री दानेन सह कथं समाजे व्यवहरणीयम् इत्यपि उपदिश्यते। एतादृशसन्दर्भाः अनेके सन्दर्भाः सन्ति। यदि किञ्चित् क्रमं पश्यामः चेत् वेदः प्रथमं वेदः किं वदति इत्युक्ते वेदः चत्वारः वेदाः, तत्र वेदः ज्ञानं ददाति, विज्ञानमपि ददाति। एवं च कर्मकाण्डः कथं किं करणीयं किं न करणीयम् इति विधिः
निषेधश्च उच्यते। वेदः वेदानन्तरं शास्त्राणि अथवा दर्शनानि इति स्वीकुर्मः। वेदे यदुक्तमस्ति तदेव शास्त्रेषु तत्तद् मतानुसारं स्वीय मतानुसारं लिखितम्। अहं शास्त्रे किं मूल्यमुक्तम् इति किञ्चित् संक्षिप्तं वदामि। उदाहरणार्थं वयं चार्वाकं स्वीकुर्मः। चार्वाकमपि एकं दर्शनमेव, तदपि भारतीयं दर्शनं। भारतीयं दर्शनं वदन्ति आस्तिकाः नास्तिकाः इति, तथापि तस्मादपि अस्माभिः मूल्यं स्वीकर्तुं शक्यते। तर्हि चार्वाकिनः किं वदन्ति इत्युक्ते लौकिकज्ञानं व्यावहारिकं ज्ञानं ते बोधयन्ति। चार्वाकिनः लौकिकं व्यावहारिकज्ञानं कथं प्रवर्तितव्यम् इति, लोके कथं जीवनीयमिति, तत्रापि सचेतनं कथं जीवनीयमिति, पूर्णतया सचेतनाः भूत्वा कथं जीवनीयमिति ते बोधयन्ति। इतोपि किम् अपेक्षते? एतद् अतिरिक्त किम् आवश्यकम्? एतत्तु वेद, यद्यपि वेदां न अङ्गीकुर्वन्ति इति वदन्ति नास्तिकाः, तथापि मूल्यं बोधयन्ति। लौकिकजीवनं, लौकिक आचारः कथं भवेत् इति। साङ्ख्ययोगं यदि वयं स्वीकुर्मः, साङ्ख्ययोगः द्वयमपि स्वीकुर्मः, तर्हि 25 तत्त्वानि 26 नाम वस्तुनः ज्ञानं बोधयन्ति। तर्हि इतः अपि अस्माभिः वस्तुविज्ञानं, वस्तुनः ज्ञानम्, इतः मूल्यं स्वीकर्तुं शक्नुमः। यदि न्यायवैशेषिकं स्वीकुर्मः चेत् बौद्धिकविकासं बोधयन्ति। मीमांसाशास्त्रं स्वीकुर्मः चेत् आचरणं कथं, किं न करणीयं, किं न करणीयं, निषेध प्रतिषेध नाम विधिनिषेधः अत्र उच्यते। किं करणीयं, किं न करणीयम् इत्युच्यते। वेदान्तः स्वीक्रियते चेत् प्रयोजनं वदति। प्रयोजनं नाम अहं कः, अहं कुतः आगतः, मया किं कर्तव्यम् अस्मिन् समाजे अथवा अस्यां सृष्टौ, मम लक्ष्यं किम् इति मनुष्यस्य लक्ष्यं निर्दिशति वेदान्तः। एकैकं शास्त्रम् अथ वेदतः आरभ्य काव्यपर्यन्तं यदि वयं स्वीकुर्मः चेत् एकैकं शास्त्रमपि निर्दिष्टं किमपि एकं मूल्यं बोधयति। तदनन्तरं यदि वयं विचारयामः चेत् इदानीम् आधुनिकमूल्यशास्त्रानुसारम् अस्माकं भारतीयज्ञानपरम्परायाः मुख्यं मूल्यविषयः वर्तते, मुख्यः मूल्यविषयः। तदनुसारं यदि वयं तुलनात्मकं कुर्मः चेत् धर्म अर्थ काम मोक्षाः इति चत्वारः मूल्यानि उक्तानि, प्रधानतया चत्वारि मूल्यानि। आधुनिकसन्दर्भे यदि वयं तुलनां कुर्मः, धर्मः को नाम धर्मः, को नाम धर्मः, धार्यते इति धारणात् धर्मः इति उच्यते। धारणा नाम किं? येन मनुष्येन यद् धार्यते, येन मनुष्येन यद् चिन्त्यते, यदि कर्तव्यम् इति चिन्तयति, यद् समाजाय उत्तमं तद् कर्तुं यः स एव धर्मः, तदेव सनातनवस्तुतः। इदमित्थमिति नास्ति, इदमित्थमिति नास्ति। अन्येषु धर्मेषु कदाचित्, अन्य मतेषु कदाचित् स्यात्। अत एव अयं धर्मः सनातनः इत्युच्यते। सनातने अयमेव इदमेव उत्तमम्, उत्तमम्, इदं मतम् उत्तमम्, इदं मतम् अनुत्तमम् इति कदापि सनातनधर्मे न उच्यते। मनुष्येन यद् विचार्यते, अर्थात् भारते यः जातः वर्तते, हिन्दुधर्मे यः जातः वर्तते, नाम भारतीयज्ञानपरम्परायां यः जातः वर्तते, सः स्वतन्त्रतया चिन्तयति, स्वतन्त्रतया करोति। कारणं सनातनं तदेव बोधयति। तद्धर्मः इत्युक्ते तेन स्वीकृतः यः धर्मः वर्तते, तेन स्वीकृतः यः उत्तमः मार्गः वर्तते, सः धर्मः। तेन मार्गेण आर्जितं धनं तद् अर्थः। तेनैव मार्गेण धर्म अर्थमार्गेण आर्जितः नाम स च कामः सम्पादितः, कामः मोक्षः इति। नाम ज्ञानसम्पादनेन यः यत् मोक्षः जायते, मोक्षः जायते, तत् मोक्षः इत्युच्यते। तत् इदानीं
धनं किञ्चित् आर्जनीयं चेत् धर्ममार्गेणापि आर्जितुं शक्यते, अधर्ममार्गेणापि आर्जितुं शक्यते। परन्तु भारतीय सनातन संप्रदाये अथवा भारतीय ज्ञानपरम्परायां धनं वा अर्थः वा कामः वा स च धर्ममार्गेणैव आर्जनीयः इति। तदेव धनं, तदेव वस्तुतः इदानीं वदामः चेत् वैट् मनी, अन्यथा स च ब्लैक मनी। अतः धर्ममार्गेण अर्थस्य आर्जनं करणीयम्। यदि अर्थस्य आर्जनं धर्ममार्गेण न क्रियते चेत् किं भवति? इन्कम् टैक्स् जनः गृह्णाति। अतः धर्ममार्गेण अर्थः, धर्मार्थमार्गेणैव कामः, धर्मार्थकाममाध्यमेन मोक्षस्य सम्प्राप्तिः इति अत्र उच्यते। अपि च एतत्तु वेदः अपि पाठयति, उपनिषदपि वदति, एवं च शास्त्राणि अपि एतदेव वदन्ति। पुनश्च वयं यदि काव्यं प्रति गच्छामः चेत् एतावत्पर्यन्तम् अस्माभिः वेदात् अनन्तरं शास्त्राणि, अनन्तरं धर्मार्थकाममोक्षाः, तदनन्तरं यदि वयं काव्यं प्रति गच्छामः चेत् पञ्चतन्त्रं, हितोपदेशः, शतकत्रयम् इत्यादि काव्यानि वयं पश्यामः चेत् लौकिककाव्यानि सर्वत्रापि मूल्यबोधनमेव कृतमस्ति। यदि शतकत्रयं भर्तृहरिणा विरचितं शतकत्रयं, कामसूत्रम् एवं च नीतिशतकम्, अन्यत् किमस्ति? शृङ्गारशतकं, नीतिशतकम्, अन्यत् किं शतकमस्ति महोदय, राजकुमार महोदय? वैराग्यशतकं। तत्र यदि वयं नीतिशतकं स्वीकुर्मः चेत् सज्जनसम्पत्तिः, दुर्जनसम्पत्तिः, सज्जनसङ्गतिः इति नाम्ना एव तत्र सर्वत्रापि मूल्यबोधनं कृतमस्ति। कारणं किं तत्? तत्र तस्य अर्थः कः इत्युक्तौ मनुष्येन कथं भाव्यं, मनुष्येन किं करणीयं, किं न करणीयम् इति। एवं च अन्य नीति, यदि सुभाषितरत्नभाण्डागारं स्वीकुर्मः चेत् तत्र सर्वत्रापि नीतिबोधनमेव अस्ति। परोपकाराय फलन्ति वृक्षाः, परोपकाराय दुहन्ति गावः, परोपकाराय वहन्ति नद्यः, परोपकारार्थमिदं शरीरम् इति श्लोकः वस्तुतः उक्तः अस्ति समाजाय, मनुष्याय एव। परञ्च स च तस्मिन् श्लोके विद्यमान भावस्तु प्रकृतितः एव कविः स्वीकृतवान् अस्ति। परोपकाराय फलन्ति वृक्षाः, प्रकृतौ वृक्षः कश्चन भागः, स च उदाहरणं दृष्टान्तः ततः एव स्वीकृतः वर्तते। परं बोधयति कम् इत्युक्ते मनुष्यं बोधयति कविः। परोपकाराय फलन्ति वृक्षाः, वृक्षाः परोपकाराय फलन्ति, स्वीयनिमित्तं नास्ति। परोपकाराय वहन्ति गावः, वहन्ति नद्यः, नदिः अन्येषां कृते प्रवहति। समाजाय, मनुष्याय, जीवानां कृते नदिः प्रवहति। परोपकाराय दुहन्ति गावः, गावः परोपकाराय दुग्धं यच्छन्ति। अतः इदं शरीरमपि परोपकाराय एव। यथा अन्ये जीवाः जीवन्ति तथैव भवान् अपि परोपकाराय निमित्तं नास्ति इति बोधनाय कविः सुन्दरं वर्णनं करोति प्रकृतितः उदाहरणं स्वीकृत्य। एतादृशानि उदाहरणानाम् आधारेण कवयः, ऋषयः, महर्षयः तत्तत् सन्दर्भे स्वीय काव्यसन्दर्भे वा स्वीय ग्रन्थरचना सन्दर्भे वा एतदेव बोधितमस्ति। अपि च यदि वयं काव्यानि स्वीकुर्मः, काव्यं यशसे अर्थकृते व्यवहारविदे शिवेदरक्षतये सद्यः परनिवृतये कान्तासंयुततये उपदेशे। काव्यं किमर्थं पठनीयं, किमर्थं लेखनीयम् इत्युक्तौ काव्यं यशसे, भवतां
यशः वर्धनाय अर्थकृते धनार्जनाय यथा अस्माकं भारतीय ज्ञान परंपरायां धर्म अर्थ काम मोक्षः अर्थः नाम धनमूलमिदं जगत् धनं विना कथं तब उदरपोषणार्थं धनं तु आवश्यकमेव शीलाद्यं खलु धर्मसाधने शरीरपोष धर्मसाधनाय शरीरपोषणीयं शरीरपोषणाय अर्थः सम्पादनं तर्हि अर्धः सम्पादने कथम् इत्युक्ते काव्यं यशसे अर्थकृते उत्तमधनम् उदाहरणार्थं पश्यामः चेत् तर्हि चलच्चित्रस्य निर्माणं क्रियते तस्मै चलच्चित्रम् इत्युक्ते एकं काव्यमेव दृश्यकाव्यम् अद्यतनं दृश्यकाव्यं प्राचीनं दृश्यकाव्यं नाटकम् एकं नाटकं नाटिका दशरूपकाणि पूर्वम् आसन् इदानीं तस्यैव रूपकस्य एकं नूतनम् आधुनिक प्रक्रिया भवति चलच्चित्रम् चलच्चित्रस्यापि इदानीं पुनः नूतन प्रक्रिया ओटीटी मध्ये अनेकाः आगच्छन्ति ओटीटी प्लाट्फार्म् मध्ये परन्तु नाटकम् अस्माकं प्राचीन परम्परा भारतीय ज्ञान परम्परायां नाटकस्य एकं महत्त्वम् अस्ति काव्यस्य महत्त्वं तत्रापि नाटकस्य महत्त्वम् इतोपि अधिकम् अस्ति भरतेन तत्र नाट्यं कथं भवेत् नाटकम् इत्यादिकम् उक्तवान् तदनन्तरं दशरूपकारः तत्रापि रूपणे कथं भवेयुः इति इतोपि सरलतया उक्तवान् अस्ति तर्हि एकः शब्दः अपि काव्यम् इत्युच्यते खलु तत्र रसगंगाधरकर्तेन शब्दोऽपि काव्यम् इति उच्यते अतः काव्यं यशसे अर्थकृते शिवेत रक्षते मङ्गलं मङ्गलानि कल्पयति मङ्गलानि शुभाय सूचयति यशसे अर्थकृते शिवेत सत्यः परनिवृतये सन्देहान् निवृत्तयति निवारयति व्यवहारज्ञानं बोधयति एतदेव मूल्यम् कथं व्यवहरणीयं कथं न व्यवहरणीयम् उचित अनुचित ज्ञानं बोधयति काव्यं काव्यं किमर्थम् इत्युक्ते कथं व्यवहारः कर्तव्यः कथं व्यवहारः न करणीयः इति बोधनाय काव्यं बोधयति एवम् इतोपि वयं स्वीकुर्मः चेत् पुराणानि यद्यपि इति अन्ये वदन्ति तद् मिथ् नास्ति मिथ् इत्यस्य पुराणम् इत्युक्ते मिथ् मिथालजि मैथालजि इति वदन्ति अत्र अस्माभिः न अङ्गीक्रियते नेतरा पुराणे मिश्रितं स्यात् काव्यं वस्तुतः त्रिविधं भवति इतिहासः एवं च काल्पनिकं मिश्रमं पुराणानि कदाचित् कुत्रचित् घटनाः मिश्रिताः काल्पनिकाः स्युः परन्तु सर्वाण्यपि पुराणानाम् आधारः काल्पनिकः नास्ति यत्किञ्चित् वा भवतु परन्तु पुराणेषु ऋषिः नाम महर्षि वेदव्यासेन पुराणेषु अनेके सन्दर्भेषु मनुष्येन कथं जीवनीयं मनुष्यः कथं भगवत् स्वरूपः भवितुमर्हति इति दर्शितवान् अस्ति तत्र इति इतिहासं स्वीकुर्मः चेत् रामायणमहाभारतेपि महाभारतस्य अन्तर्भागः भगवद्गीता गीतायां 16 अध्याये तत्र भगवत् स्वरूपः नाम भगवत् लक्षणानि कथं मनुष्येन भाव्यमिति इति 16 अध्याये प्रथम श्लोकद्वये उच्यते अभयं सत्त्वसंशुद्धिः ज्ञान योग व्यवस्थितिः दानं दमश्च यज्ञश्च स्वाध्यायस्तपार्जव अभयं भयरहितम् इत्यादि तत्र प्रथम श्लोकद्वये भगवतः लक्षणानि गुणाः श्लोकत्रये राक्षसस्य गुणाः उक्ताः सन्ति यदि मनुष्येन प्रथम श्लोकद्वये गुणाः उक्ताः तान् गुणान् यदि आचरति मनुष्यः न केवलं मनुष्यः अपि च भगवत् स्वरूपः भवति दैवासुर गुणाः यदि श्लोक तदनन्तर श्लोकत्रये असुरलक्षणाः असुरगुणाः उक्ताः वर्तन्ते किम् एतत् सर्वम् आचारः खलु आचारमीमांसा नाम मूल्यान्येव खलु
मनुष्येन मनुष्यः कथं दैवः भवितुमर्हति, न केवलं मनुष्यः मनुष्यः अपि च दैवः कथं भवितुमर्हति इति तत्र भगवद्गीतायां भगवान् कृष्णः अर्जुनाय बोधयन् संपूर्ण भारत समाजाय बोधितवान् अस्ति। एवं रूपेण भारतीय ज्ञान परंपरा इत्युक्तौ संस्कृत वाङ्मयः संपूर्ण भारते याः काः अपि आधुनिक भाषाः वर्तन्ते तासु भाषासु इदानीं यत् ज्ञानं निबद्धम् अस्ति एतस्य संपूर्ण वाङ्मयस्य मूल आधारस्तु संस्कृत वाङ्मयः एव। संस्कृत वाङ्मय आधारित अथवा संस्कृत वाङ्मये यत् लिखितमस्ति ज्ञानं तद् ज्ञानेन अथवा तद् ज्ञान आधारेण भारतीय भाषासु यत् ज्ञानं पुनः लिखितमस्ति अथवा स्वीय स्वीय बुद्ध्या रचितमस्ति तदपि भारतीय ज्ञान परंपरायामेव अंतर्भवति। परन्तु मूलं तु संस्कृत वाङ्मयः एव। अतः भारतीय ज्ञान परंपरायां यानि मूल्यानि उक्तानि तान्येव मूल्यानि इति मम विचारस्तु नास्ति महोदय। मम विचारः अयं वर्तते, उदाहरणार्थम् इदानीं रामचरितमानसम् इति अवधिभाषायां लिखितमस्ति खलु, अवधिभाषायामेव वा? हा, किं रामचरितमानसं भारतीय ज्ञान परंपरा नास्ति वा? अथवा कन्नड पंपकवि, कन्नड देशे पंपकविः इति अस्ति, सः महाभारतं रचितवान् अस्ति कन्नड भाषायाम्। एवं च आन्ध्रदेशे नन्नया तिक्कना यर्रना इति कवित्रयं महाभारतस्य अनुवादं कृतवन्तः। किं तद् भारतीय ज्ञान परंपरा नास्ति? एवं च ओडिस्सा देशे ओडिया भाषायां, केरल देशे केरल भाषायां महाभारतस्यैव अनुवादः कृतः, परन्तु स्वीय बुद्धिः अपि संयोज्य तत्र कदाचित् काव्यं रचितवान् स्यात्, परं तदपि भारतीय ज्ञान परंपरा एव, तत्रापि मूल्यानि उक्तानि। अतः भारतीय ज्ञान परंपरा बहु विशाला वर्तते। सर्वत्रापि कविभिः ऋषिभिः महर्षिभिः किं कृतम् इत्युक्ते ज्ञान विज्ञानेन सह मूल्यान्यपि नाम आचारः अपि योजितः। बहुधा अहं न्यूस् चैनल्स् नाम वार्ता वाहिनी, वार्ता टेलिविजन् दूरदर्शन्याः पश्यन् एतदेव मया अवगतमस्ति। ये केपि नास्तिकाः नाम जनविज्ञान वेदिका इति एका वेदिका अस्ति, ते एवं वदन्ति इदानीं ज्योतिषमस्ति, ज्योतिषसिद्धान्तमस्ति, फलितमपि अस्ति। सिद्धान्तज्योतिषं ते अङ्गीकुर्वन्ति, फलितज्योतिषं न अङ्गीकुर्वन्ति। परन्तु सिद्धान्तज्योतिषेण सह तत्र किं मङ्गलाचरणं, मङ्गलादि, मङ्गलमध्य, मङ्गलान्तानि इति मङ्गलानि त्रिविधानि। तत्र सिद्धान्तज्योतिषं सैन्स् विज्ञानत्वेन स्वीकुर्वन्ति, परन्तु तत्र मङ्गलादि, मङ्गलमध्य, मङ्गलान्तं तैः न अङ्गीक्रियते। वराहमिहिरः भवतु, ये केपि अन्ये ज्योतिष्काः सन्ति, तान् सर्वान् केचन विज्ञानम् उक्तवन्तः, बहु उत्तमं, वयम् अङ्गीकुर्मः इति वदन्तः एव, परन्तु अस्माभिः धार्मिकविषयः न अङ्गीक्रियते। अर्थात् अस्माभिः अत्र किम् अवगन्तव्यम् इत्युक्ते विज्ञानं भवतु, समाजविषयः भवतु, ज्ञानं वा भवतु, एतस्य सर्वस्यापि प्रयोजनं मनुष्येन एतस्य विनियोगः करणीयः, मनुष्येन एतस्य उपयोगः करणीयः। तद् सक्रममार्गेण तस्य ज्ञानविकासाय, तस्य आनन्दाय भवेत्, तत्तु धर्ममार्गेण समाजे गच्छेत् इति कृत्वा सर्वत्रापि आचारं योजितवन्तः। तद् धर्मः इति न चिन्तनीयः, आचारः एव मूल्यम्। कथम् इत्युक्ते अहं लौकिक उदाहरणम् एकं द्वयम् उक्त्वा अहं समापयिष्यामि।
इदानीं पश्यन्तु, वैद्यविद्या अस्ति, वैद्यविद्या हौस् सर्जन् इति उच्यते, नाम MBBS इत्यादि MD इत्यादि क्रियते खलु। तत्र वैद्यविद्यया सह यदि मूल्यं न बोध्यते चेत् किं भवति? कश्चन डाक्टर् भवति, कश्चन लायर् भवति, नो चेत् कश्चन इंजिनियर् भवति, तेषां कृते अपि मूल्यं बोधनीयमेव, यद्यपि एतद् विज्ञानमस्ति। नाम भारतीयाः प्राचीन ऋषिः महर्षिः विज्ञान विज्ञानस्य आचारः किमर्थं योजितः इत्युक्तौ एतदर्थमेव अस्ति। इदानीं वैद्यविद्यां पठति, सः बहु किमपि व्ययं करोति, वैद्यविद्यायाः डिग्री प्राप्तुं, स्नातकः भवितुं बहु किमपि सः धनं ददाति, कथञ्चित् डिग्री प्राप्नोति, परिश्रमेणैव प्राप्नोति। परं बहिरागमनानन्तरं कथं सः अर्जयति? तत्र कोऽपि धर्मः अस्ति वा? धर्ममार्गेण अर्थः अर्जितः वा? तर्हि धर्ममार्गेण अर्थः नार्जितः चेत् कथं समाजः किं भवति? समाजे किं भवति? हास्पिटल गच्छति, वैद्यालयं प्रति गच्छति, सः बिल् दृष्ट्वा पुनः मरिष्यति। कारणं किं? वैद्यविद्यया सह यदि आचारः न योज्यते चेत्, नाम भवते वैद्यविद्यायाः पदं नाम डिग्री दीयते, परम् एतेन समाजे भवद्भिः बहु किमपि करणीयं, समाजाय सेवा करणीया इति मूल्यं न बोध्यते चेत्, आचार संहिता न बोध्यते चेत्, सः बहिः गत्वा समाजं लुण्ठति, समाजे चोरयति। अतः एव भारतीयाः भारतीयज्ञानपरम्परायां यत्र कुत्रापि यत्किञ्चित् ज्ञानविज्ञानम् उक्तमस्ति, निरूपितमस्ति, तेन सह आचारः योजितः। तदेव उक्तं खलु चरकसंहिता, सुश्रुतसंहितायामपि सुश्रुतेन चरकेन तत्र लिखन् प्रथमे एव वैद्य अध्यापकेन कथं भाव्यं, वैद्य छात्रेण कथं भाव्यम् इति आचारः उक्तः। तदनन्तरमेव पुनः अन्ते कथं सर्जरी करणीयम् इत्यादि इत्यादि अन्ते चर्चा कृता अस्ति। परन्तु प्रथमं कृतमस्ति आचारः, कथं वैद्यछात्रेण भाव्यम्। प्रातः उत्तिष्ठेत्, किं किं कुर्यात्, किं न कुर्यात्, तत्सर्वम् अहं न स्मरामि, परन्तु तत्र उक्तमस्ति, आवश्यकं चेत् पठन्ति चेत् अवश्यम् अवगम्यते। एवं च मनुस्मृतिः स्वीकुर्मः, मनुस्मृतौ अपि तदेव उक्तमस्ति। वयं मूल्यदृष्ट्या पश्यामः चेत् सर्वं मूल्यमेव दृश्यते। इदानीम् आधुनिकमूल्यशास्त्रम्, आधुनिकं शिक्षाशास्त्रे मूल्यविचारः एवं क्रियते, मूल्यं साक्षात् न बोधनीयं, नाम आचारः साक्षात् न बोधनीयः, आचारः दर्शनीयः। अर्थात् वाल्यूस् आर् caught not taught इति उच्यते। मूल्यानि आचरणीयानि न तु बोधनीयानि इति उच्यते। एतत् आंग्ल नाम अंग्रेजी वालों ने बोला है, ये भारतीय वालों ने नहीं बोला है। वैल्यूज आर टॉट नॉट टॉट। इसका मतलब क्या है? शब्दः अस्ति मूल्यं कदापि न बोधनीयं, भवान् एतत् न करोतु, भवान् एतत् करोतु, ऐसा नहीं बोलना, एवं न वक्तव्यम्। यत् तस्मै वक्तव्यं तद् कृत्वा दर्शनीयम् इति वस्तुतः मूल्यं वदति, नाम मूल्यशास्त्रम् एकदेव वदति। तदेव खलु भारतीयैः कृतमस्ति। कुत्रापि एवं करोतु, एवं न करोतु इति न उक्तं, कृत्वा दर्शितम्। सिम्पलि वक्तव्यं चेत्, सारगर्भितं वक्तव्यं चेत् कृत्वा दर्शितम्, आचार्यैः कृत्वा छात्रेभ्यः दर्शितम्। अत एव तस्य नाम आचार्यः। आचारं ग्राहयति इति न, आचारं गृहीत्वा आचरणं कृत्वा अनन्तरं ग्राहयति इति कृत्वा आचार्यः भवति। इत्येवं रूपेण वेदतः आरभ्य अन्तिमं काव्यं भवति, अन्तिमकाव्यपर्यन्तम् अर्थात् वेदः, वेदेषु उपनिषत्सु, वेदेषु अपि 4 भागाः वर्तन्ते, तेषु
उपनिषत्सु शास्त्रेषु दर्शनेषु पुराणेषु काव्येषु सर्वत्रापि विषयेन सह मूल्यम् आचारः योजितः। तदेव आधुनिकशास्त्रमपि वदति, आधुनिकशिक्षाशास्त्रमपि वदति, आधुनिक एजुकेशनल वैल्यू एजुकेशन नाम मूल्यशिक्षा अपि एतदेव वदति। भवान् साक्षात् मूल्यं न बोधयतु, केनचित् विषयेन सह मूल्यं बोधयतु। उदाहरणार्थं कथामाध्यमेन मूल्यं बोधयतु, कथामाध्यमेन मूल्यं बोधयतु। किं बोधयति? किमपि कथां बोधयति, परन्तु किं बोधयितुमिच्छति, किं मूल्यं बोधयितुमिच्छति? त्यागगुणः इति बोधयितुमिच्छति वा? तर्हि त्यागगुणः कथं भवेत् इति एकां कथां स्वीकृत्य कथामाध्यमेन बोधयति। चतुरतां दर्शयितुमिच्छति, एका कथामाध्यमेन बोधयति। तदेव कृतमस्ति भारतीयैः। श्लोकं यदि नीतिशतकं स्वीकुर्मः चेदपि, यदि सुभाषितरत्नभाण्डागारं स्वीकुर्मः चेदपि, तत्र सुभाषितरत्नानि सङ्कलनात्मकग्रन्थः विभिन्नेषु, नाम तत्र महाभारतात् तत्र अन्यत्र ग्रन्थेभ्यः स्वीकृतः कश्चन सङ्ग्रहग्रन्थः वर्तते। तथापि कविः एवमेव कृतमस्ति, प्रकृतितः उदाहरणं, नो चेत् इतिहासतः उदाहरणम् अथवा दृष्टान्तः स्वीकृत्य अस्मभ्यं मूल्यं बोधितवान् अस्ति। अतः इदानीं 2020 शिक्षानीति, राष्ट्रीय शिक्षानीतिः किं वदति इत्युक्ते, भारतीय संस्कृतिः, भारतीय ज्ञानपरम्परा आधारिता शिक्षानीतिः अथवा भारतीय ज्ञानपरम्परा आधारित पाठ्यचर्या इदानीं निर्मातव्या इति दृढं सूचितमस्ति। भवान् फिजिक्स पाठयतु, केमिस्ट्री पाठयतु, बायोलॉजी पाठयतु अथवा भाषां पाठयतु, परञ्च भारतीय संस्कृति, भारतीय मूलमपि तत्र योजनीयम्। अतः जान् डीवी इति कश्चन दार्शनिकः, आधुनिक नाम सः शिक्षायाः आधुनिकत्वं कर्तुं सः मूलः अस्ति। सः समाज आधारितः पाठ्यक्रमः रचनीयः इति वदति। तर्हि अहम् एकमेव प्रश्नं करोमि, भारतीयसमाजः मूल्य आधारितः समाजः। सर्वमपि वयम् आचरणेन आचरणं कृत्वा तानि मूल्यानि प्रदर्शयामः, मूल्यानि धारयामः। परन्तु एतस्मिन् समाजे भारतीय संस्कृति अथवा भारतीय सनातन धर्मानुसारम् आधारितः समाजे कथं वयं मूल्यरहितं पाठ्यक्रमं वा मूल्यरहित पाठ्यचर्यां वा स्वीकृत्य छात्रान् नाम पुनः समाजं निर्मास्यामः। अतः एतद् अत्यन्तः मुख्यः विषयः अस्ति। पाठ्यक्रमे, पाठ्यचर्यायाम् अस्माकं भारतीय ज्ञानपरम्परायां यानि मूल्यानि उपनिषत्तानि, तानि मूल्यानि पाठ्यचर्यायां, पाठ्यक्रमे च संयोज्य छात्राः यदि बोध्यन्ते, समाजाय यदि दीयन्ते, अवश्यम् अयं समाजः अथवा इदं भारतं पुनः विश्वगुरुः अवश्यम् अचिरादेव भविष्यति। यथा प्रधानमन्त्री महोदयेन उक्तमस्ति, 2047 भारतं विकसितं राष्ट्रम् इति वक्तव्यम्। डेवलप्ड कंट्री इति वक्तव्यम्। इत्युक्ते डेवलप्ड कंट्री नाम केवलं टेक्नालजी माध्यमेन नास्ति, अस्माकं संस्कृतिद्वारा, अस्माकम् आचारव्यवहारद्वारा एव भारतं पुनः विश्वगुरुः विकसितं राष्ट्रं भवितुमर्हति इति अहं चिन्तयामि। एवं च एतादृशम् अवकाशं दत्तवद्भ्यः अस्माकं डॉक्टर राजकुमार महोदयेभ्यः, एवं च नीलाभ महोदयस्य कृते, एवं च अन्ये एतेषां पृष्ठतः एतेषां कृते प्रेरकाः ये वर्तन्ते, तेभ्यः सर्वेभ्यः अपि मम पक्षतः
भूयो भूयो धन्यवादान् वितीर्य विरमामि। नमस्कारः। इति मध्ये मध्ये दोषाः सन्ति, एवं च किञ्चित् अन्यकार्ये आसम् इति कृत्वा सम्यक् कतिचन बिन्दवः विलिख्य वक्तव्यमिति पीपीटी दर्शितमिति चिन्तितं, परन्तु केनचित् कारणेन दर्शितुम् अशक्तः आसं, क्षन्तव्यः। अग्रे कदाचित् इतोपि उत्तमं वक्तुं प्रयासं करिष्यामि। जानामि महोदय, तद् व्यस्तता अस्ति, अन्ये कार्यक्रमः अस्ति, किन्तु समयः दत्तवान्, बहु बहु धन्यवादः महोदय। अहं जानामि समयः बहु अस्ति, किन्तु अन्ये कार्यक्रमः अस्ति, किन्तु समयः बहुत बहुत धन्यवादः। और उत्कृष्ट व्याख्यानम् अद्य व्याख्यानं उत्कृष्ट व्याख्यानं, बहुत बहुत धन्यवादः। मिलामः।